श्री गुरुभ्यो नमः। वागीशाद्यास्तु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अथ चतुर्थं धर्मस्य प्रत्यक्षादि अगम्यत्वाधिकरणम्। अस्मिन् प्रथमे पादे द्वितीये अधिकरणे धर्मस्य प्रमाणम् एवं लक्षणं च संभवति इति निरूपितम्। ततः तृतीये अधिकरणे प्रसंगात् प्रमाण विषयकः विचारः कृतः वर्तते। अधुना चतुर्थे अध्याये धर्मे न केवलं शब्दः अर्थात् आगमः प्रमाणं भवति, किन्तु प्रत्यक्षादि अपि प्रमाणं भवति इति पूर्वपक्षी कथयति। तथा च द्वितीयाधिकरणेन सह अस्य चतुर्थाधिकरणस्य आक्षेपिकी संगतिः वर्तते। अस्मिन् अधिकरणे श्लोकद्वयं वर्तते। प्रत्यक्षादिभिरप्येषः गम्यते विधिनैव वा अक्षादीनां प्रमाणत्वात् मेयधर्मावभासिता वर्तमानैकविषयम् अक्षं धर्मस्तु भाव्यसौ अक्षमूलोऽनुमानादिः तेन विध्येकमेयता। अक्षं प्रत्यक्षम् इंद्रियम् प्रत्यक्षादीनां प्रमाणत्वात् प्रमेयावभासकत्वं तावत् अविवादम्। पूर्वपक्षिणः मते वा अस्तु सिद्धान्ते वा अस्तु प्रत्यक्षादीनां प्रमाणत्व विषये प्रमाणत्वम् अस्ति इत्यस्मिन् विषये नास्ति विवादः। प्रत्यक्षस्य अनुमानस्य शब्दस्य उपमानस्य वा प्रमाणत्वं वर्तते, अतः तस्मिन् विषये विवादो नास्ति। प्रत्यक्षादीनां प्रमाणत्वात् प्रमेय अवभासकत्वं वर्तते अस्मिन्नपि विषये, अर्थात् प्रमाणं प्रमेयं बोधयति इत्यस्मिन्नपि विषये विवादो नास्ति। पश्यन्तु, प्रत्यक्षादीनां प्रमाणत्वे विवादो नास्ति, तेषां प्रमेय अवबोधकत्वे वा विवादो नास्ति। एवमेव धर्मः प्रमेयः इत्यस्मिन्नपि विषये विवादो नास्ति। तद् अग्रे निरूप्यते। धर्मश्च प्रमेयः कथमिदम् अवगम्यते? अनुमानं प्रमाणं प्रदर्शयति। असंदिग्ध अविपर्यस्तत्वे सति बुध्यमानत्वात् घटादिवत्। पश्यन्तु, अयं घटो न वा इति संशयः चेत् अस्मिन् संशये यः विषयत्वेन भासते घटः सः न प्रमेयः, प्रमाविषयः नास्ति, किन्तु संदिग्धः संशय विषयः वर्तते। एवमेव पटे घटज्ञानं चेत् तत्र विद्यमानः यः घटः विषयः अवभासते सः न प्रमेयः, प्रमाविषयः नास्ति, अप्रमाविषयत्वात्। प्रत्युत घटे घटज्ञानम् उत्पन्नं चेत्, अयं घटः इति ज्ञानम् उत्पन्नं चेत् तत्र प्रमाविषयत्वं तस्य घटस्य वर्तते। स एव घटः प्रमेयः, प्रमाविषयः। तादृशं स्थलं स्वीकृत्य अत्र अनुमानं प्रदर्शितम्। असंदिग्ध अर्थात् संशय अविषयत्वे सति, अविपर्यस्तत्वे सति, अयथार्थ अविषयत्वे सति, अप्रमा अविषयत्वे सति इत्यर्थः। असंदिग्ध अविपर्यस्तत्वे सति
बुद्ध्यमानत्वात् प्रमाणबोधितत्वात् प्रमेय विषयत्वात् घटादिवत् अयं घटः इति प्रमा यत्र वर्तते तादृश प्रमा एव अत्र दृष्टान्तः। प्रमा विषयः यः घटः सः दृष्टान्तः। तथा च अनेन अनुमानेन धर्मस्य प्रमेयत्वं सिद्ध्यति। धर्मः प्रमेयः असंदिग्ध अविपर्यस्तत्वे सति बुद्ध्यमानत्वात् इति हेतुः घटादिवत् इति दृष्टान्तः। अनेन अनुमान प्रमाणेन पूर्वपक्षिणा किं साधितम् इत्युक्ते धर्मस्य प्रमेयत्वं साधितम्। पूर्वस्यां पङ्क्तौ प्रत्यक्षादीनां प्रमाणत्वादित्यस्यां पङ्क्तौ कः विषयः निरूपितः पूर्वपक्षिणा? प्रत्यक्षादीनां प्रमाणत्वं साधितम्। अग्रिमपङ्क्त्या अर्थात् अनुमानेन धर्मस्य प्रमेयत्वं साधितम्। तथा च धर्मः अपि प्रत्यक्षादिगम्यः प्रमेयत्वात् इति पूर्वपक्षिणाम् अभिप्रायः वर्तते। घटादिवत् धर्मः प्रत्यक्षादि प्रमेयः प्रत्यक्षादिबोध्यः प्रमेयत्वात् घटादिवत् इति पूर्वपक्षिणः वक्तव्यः अभिप्राय विषयः वर्तते। तस्मात् प्रत्यक्षादिभिः अपि एषः धर्मः अवगम्यते इति प्राप्ते एतावत्पर्यन्तं पूर्वपक्षः सिद्धान्तः उच्यते। धर्मस्य प्रमेयत्वे अपि प्रत्यक्षयोग्यता नास्ति। धर्मः प्रमेयः अस्मिन् विषये विप्रतिपत्तिर्नास्ति, परन्तु तस्य प्रत्यक्षयोग्यता नास्ति अलौकिकविषयत्वात्। तदेव सिद्धान्तिना उच्यते धर्मस्य प्रमेयत्वे अपि प्रत्यक्षयोग्यता नास्ति। कुतः? प्रत्यक्षप्रमाणस्य वर्तमानमात्र विषयत्वात् वर्तमानैकगम्यत्वात् वर्तमान विषयमेव बोधयति प्रत्यक्षादि प्रमाणम्। अतः भावी पदार्थस्य धर्मस्य प्रत्यक्षगम्यत्वं नास्ति इति सिद्धान्तिनाम् अभिप्रायः। किञ्च एतदुपरि कश्चन प्रश्नः भवेत् कदाचित्, प्रत्यक्षं धर्मे न प्रमाणम्, अस्तु तथैव अनुमानादि प्रमाणमस्तु धर्मे इति चेत् न। कुतः? तन्निरूपयति सिद्धान्ती। यस्तु विषयः यः विषयः प्रत्यक्षस्य अत्यन्तम् अविषयः प्रत्यक्षप्रमाणगम्यः नास्ति, तत्र अनुमानादीनां कैव कथा किमु वक्तव्यम् इति कैमुतिकन्यायेन प्रश्नः। अर्थात् प्रत्यक्षस्यैव यत्र प्रवृत्तिर्नास्ति, यस्मिन् विषये प्रवृत्तिर्नास्ति, तत्र किमु वक्तव्यम्? अनुमानादीनां प्रसरः अस्ति इति नैव अस्ति इत्यर्थः। किमर्थं तथा उच्यते इति चेत् अनुमानं नाम किम् अस्ति? व्याप्तिग्रहः। व्याप्तिग्रहार्थं साध्यहेतोः सामानाधिकरण्यं ज्ञातव्यं वर्तते। तदर्थं प्रत्यक्षम् अपेक्षितम्। यः कश्चन पुरुषः पूर्वं धूमवह्न्योः सामानाधिकरण्यम् अगृहीत्वा पर्वतं गतः, तत्र धूमं पश्यन्नपि सः पुरुषः वह्निविषयक अनुमानं कर्तुं न प्रभवति। कुतः? यद्यपि सः धूमं पश्यति, अथापि तस्य व्याप्तिस्मरणं नैव जायते। कुतः न जायते? पूर्वं तेन वह्निधूमयोः सामानाधिकरण्यं क्वचित् न गृहीतम्। अतः तस्मात्
प्रत्यक्षम् उपजीव्यैव अनुमानादि प्रमाणानि प्रवर्तन्ते यस्मात् तस्मात् यः विषयः प्रत्यक्षेणैव नैव अवगम्यते सः विषयः अनुमानादि प्रमाणैः अवगन्तुं न शक्यः एव। एतत् सर्वं मनसि निधाय कैमुतिकन्यायेन सिद्धान्ती कथयति यस्तु विषयः प्रत्यक्षस्य अत्यन्तम् अविषयः तत्र अनुमानादीनां कैव कथा वर्तते। न प्रवर्तन्ते अनुमानादीनि प्रमाणानि इत्यर्थः। तत्रैव विवरणं क्रियते। क्वचित् प्रत्यक्षेण गृहीते व्याप्त्यादौ हेतुसाध्ययोः सामानाधिकरण्यं गृहीतं चेदेव पश्चात् अनुमानादीनां प्रवृत्तिर्भवति। क्वचित् प्रत्यक्षेण गृहीते सामानाधिकरण्ये गृहीते व्याप्त्यादौ गृहीते इत्यस्य कस्य गृहीते व्याप्त्यादौ गृहीते व्याप्तिः एव सामानाधिकरण्य शब्देन उच्यते। तथा च व्याप्त्यादौ गृहीते पश्चात् अनुमानादीनां प्रवृत्तिर्भवति। तस्मात् विधिनैव धर्मः अवगम्यः। तथा च द्वितीयाधिकरणे यः सिद्धान्तः उक्तः आगमः शब्दः धर्मे प्रमाणम् इति तत् पुनः दृढीकृतं वर्तते अस्मिन् अधिकरणे। अयं समग्रोऽपि विषयः श्लोके संगृहीतः वर्तते। कथमिति अधुना प्रतिपाद्यते। प्रत्यक्षादिभिरप्येषः गम्यते विधिनैव वा इत्यनेन संशयः प्रदर्शितः। धर्मः प्रत्यक्षादिभिः अपि गम्यते विधिना एव वा इति संशयः प्रदर्शितः। इतः परं पूर्वपक्षः वक्तव्यः। अक्षादीनां प्रमाणत्वात् मेयधर्मावभासिता यस्मात् प्रत्यक्षादि प्रमाणं भवति किंच धर्मः अपि प्रमेयः तस्मात् प्रत्यक्षादि प्रमाण विषयः भवति प्रमेयः धर्मः। अक्षादीनां प्रमाणत्वात् मेय धर्म अवभासिता वर्तते। मेय धर्म अवभासिता नाम प्रमेय बोधकत्वं प्रमाणानां वर्तते इति पूर्वपक्षः। पूर्वपक्षे युक्तिः प्रदर्शिता। अधुना सिद्धान्तः उच्यते। वर्तमानैकविषयम् अक्षम् इन्द्रियं वर्तमानैकविषयं न तु भाविविषयम्। इत्युक्ते भाविविषय बोधकत्वं प्रत्यक्ष प्रमाणस्य नास्ति। वर्तमान इत्युक्ते चक्षुरिन्द्रिय सन्निकृष्टः यः पदार्थः तद्विषयक प्रमेयमेव जनयति इन्द्रियम् इत्यर्थः। वर्तमानैकविषयम् अक्षम्। धर्मः तादृशः अस्ति वा इति चेत् न। धर्मस्तु भाव्यसौ अलौकिकः पदार्थः। वर्तमान विषयः नास्ति, भावि पदार्थः। धर्मस्तु भावि असौ धर्मः भावि वर्तते न वर्तमानः। अक्षमूलः अनुमानादिः यद्यपि प्रत्यक्षादीनां धर्मे प्रमाणं नास्ति अथापि अनुमानादीनाम् अस्तु इति प्रश्नः पृष्टः। तस्य उत्तरम् उच्यते। अक्षमूलः अनुमानादिः यस्मात् अनुमानादि प्रमाणानि प्रत्यक्षम् उपजीव्यैव तिष्ठन्ति तस्मात् प्रत्यक्षस्यैव अप्रवृत्तौ एतेषां तु प्रवृत्तिः नैव प्रष्टव्या। अनुमानादिः तेन तस्मात् अर्थात् प्रत्यक्षादिभिः अगम्यत्वात् धर्मः विध्येकमेयता। आगम प्रमाणैक गम्यः धर्मः इति समग्रोऽपि अधिकरण विषयः श्लोकद्वयेन संगृहीतः वर्तते। अथ
पंचमं चोदना प्रामाण्याधिकरणम्। पूर्वस्मिन् अधिकरणे प्रत्यक्षादीनां प्रमाणानां धर्मे प्रामाण्यं नास्ति, केवलम् आगमस्यैव विधेः एव धर्मे प्रामाण्यम् अस्ति इति सिद्धान्तिना निरूपितम्। पुनः पूर्वपक्षी कथयति अस्मिन् अधिकरणे आगमस्यापि धर्मे प्रामाण्यं नास्ति इति आक्षिपति। अतः पूर्वाधिकरणेन अस्य अधिकरणस्य आक्षेपिकी संगतिः वर्तते। सिद्धान्तिना आक्षेपस्य समाधानं दीयते। आगमस्यैव धर्मे प्रामाण्यं वर्तते, आगमस्य धर्म प्रामाण्यम् अस्त्येव इति निरूप्यते। अस्मिन् अधिकरणे श्लोकद्वयं रचितं वर्तते। अबोधको बोधको वा न तावद् बोधको विधिः, शक्तेरलौकिके धर्मे ग्रहणं दुर्घटं यतः, समभिव्याहृते धर्मे शक्तिग्रहण संभवात् बोधकस्य विधेर्मात्वम् अनपेक्षतया स्थितम् इति। पूर्वपक्षी कथयति यथा धर्मे प्रत्यक्षादीनां प्रामाण्यं नास्ति, तथा विधेः अपि नास्ति प्रामाण्यम्। कुतः एवं कथयति, कां युक्तिं प्रदर्शयति इति चेदुच्यते शक्तिग्रहणपूर्वकं हि प्रामाण्यम् आप्तवाक्यस्य लोके दृष्टम्। शक्तिश्च लोकप्रसिद्धे गवादौ गृह्यते, धर्मस्तु अलौकिकः, अतः तत्र शक्तिग्रहणं दुर्घटम्। तस्मात् विधेः अबोधकत्वात् न धर्मे प्रामाण्यम् इति वदति। अस्य कः अर्थः इति चेत्, आप्तेन किञ्चित् वाक्यम् उक्तम् इति चिन्तयतु। तस्मिन् वाक्ये बहवः शब्दाः भवन्ति। तेषां शब्दानां कः अर्थः इति यावत् न जानाति कश्चन पुरुषः, तावत् आप्तवाक्येन कश्चन अर्थः अन्वयः न बोधितः एव भवति। कुतः? अयं शब्दः अस्मिन् अर्थे शक्तः इति पदपदार्थयोः सम्बन्धः यः अस्ति, तस्य ज्ञानं ग्रहः अपेक्षितः। घटपदं घटरूप अर्थं बोधयति, घटपदार्थे शक्तम् इति शक्तिग्रहः सम्बन्धग्रहः, पदपदार्थयोः यः सम्बन्धः स एव सम्बन्धः शक्ति इत्युच्यते। ईश्वर इच्छा शक्तिः इति निरूप्यते किल, तदेव। तर्हि तादृश शक्तिग्रहः यस्य भवति तस्यैव शाब्दबोधः भवति, अन्यथा न भवति। इदं तु लोके सिद्धम्। एतादृश शक्तिग्रहः कथं भवति इत्युक्ते तत्र शास्त्रे बहवः उपायाः प्रदर्शिताः वर्तन्ते। शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्याद्व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति शक्तिग्रह उपायाः बहवः निर्दिष्टाः वर्तन्ते। परन्तु एते उपायाः शक्तिग्रहं कथं जनयन्ति इत्युक्ते, लोके प्रसिद्धे पदार्थे एव शक्तिग्रहं जनयन्ति। घटपदस्य लोकप्रसिद्धे घटरूप अर्थे शक्तिं बोधयन्ति, जनयन्ति एते उपायाः। अलौकिके अत्यन्तम् अपरिचिते पदार्थे शक्तिग्रहः नैव सम्भवति। धर्मस्तु भवता सिद्धान्तिना
अलौकिकः कश्चन पदार्थः इति उच्यते। तर्हि कथम् एतैः उपायैः शक्तिग्रहः भवति? नैव भवति इत्यभिप्रायः। तदेव वदति शक्तिग्रहणपूर्वकं हि प्रामाण्यम् आप्तवाक्यस्य लोके दृष्टम्। शक्तिश्च लोकप्रसिद्धे गवादौ एव गृह्यते, न तु लोक अप्रसिद्धे अर्थे शक्तिग्रहः भवति। तदेव वदति धर्मस्तु अलौकिकः भवतां सिद्धान्तिनां मते, अतः तत्र धर्मविषये शक्तिग्रहणं दुर्घटं नैव भवति इत्यर्थः। तेन कः दोषः इति चेत् उच्यते तस्मात् विधेः अबोधकत्वात्। कुतः? धर्मः अलौकिकः, तर्हि विधिशब्दस्य अर्थः अयमेव इति कथमपि ज्ञातुं न प्रभवामः। तर्हि विधिशब्देन कश्चन अर्थावबोधः न भवति। तस्मात् अबोधकत्वरूपम् अप्रामाण्यं विधेः संभवति इति पूर्वपक्षिणा उच्यते। अप्रामाण्यं बहुविधं वर्तते। अबोधकत्वरूपम् अप्रामाण्यं, बाधितार्थबोधकत्वरूपम् अप्रामाण्यम्, अन्यसापेक्षरूपम् अप्रामाण्यम्, अनित्यत्वरूपम् अप्रामाण्यम् इत्येवं रूपेण शब्दविषये अत्र बहुविध अप्रामाण्यप्रकाराः निर्दिश्यन्ते। तेषु अस्मिन् अधिकरणे पूर्वपक्षी शब्दस्य अबोधकत्वरूपम् अप्रामाण्यम् अस्ति इति कथयति। एवं रूपेण पूर्वपक्षे प्राप्ते सिद्धान्ती कथयति यथा प्रभिन्न कमलोदरे मधूनि मधुकरः पिबति इत्यत्र मधुकरपदस्य अर्थम् अजानन् अन्यपदार्थम् अवगत्य तत्समभिव्याहारात् कमलस्य मध्यगते मधुपानं कुर्वति दृश्यमाने भ्रमरे मधुकर शब्दस्य संगतिं गृहीत्वा वाक्यार्थं प्रतिपद्यते। तथा कारीर्या वृष्टिकामो यजेत इत्यत्र लोकप्रसिद्ध अर्थ वृष्ट्यादि लोकप्रसिद्धार्थ वृष्ट्यादि पद समभिव्याहारात् अलौकिक भावनायां विधेः संगतिं गृहीत्वा विधिवाक्यार्थं पुरुषः बुध्यते। उदाहरणपूर्वकं कथं शक्तिग्रहः इति निरूपणम् अत्र सिद्धान्तिना कृतं वर्तते। कथं पश्यन्तु। आदौ लौकिकम् उदाहरणं किञ्चित् प्रदर्शयति, एकं वाक्यं प्रदर्श्य प्रक्रियां निरूपयति। प्रभिन्न कमलोदरे मधूनि मधुकरः पिबति इति एकं वाक्यं गृहीतम्। कश्चन पुरुषः अस्मिन् वाक्ये विद्यमानानां बहूनां शब्दानाम् अर्थं जानाति। इत्युक्ते एतैः शब्दैः कः अर्थः उच्यते इति सम्बन्धग्रहः तस्य वर्तते। परन्तु मधुकर शब्दस्य अर्थं सः न जानाति, तस्य शक्तिग्रहः नास्ति इति चिन्तयन्तु। तदानीं सः किं करोति? प्रसिद्धपद समभिव्याहारात् मधुकर शब्दस्य अयमर्थः इति निश्चिनोति। तदेव अत्र प्रतिपादयति। प्रभिन्न कमलोदरे मधूनि मधुकरः पिबति इत्यत्र मधुकर पदस्य अर्थम् अजानन् अन्य पदार्थम् अवगत्य प्रभिन्न शब्दस्य कः अर्थः, कमल शब्दस्य कः अर्थः, उदर शब्दस्य कः अर्थः इत्येवम् अन्य पदार्थान् अवगत्य तत्समभिव्याहारात्, समभिव्याहारो नाम सामीप्यं सन्निधिः, प्रसिद्धपदं नाम एतेषां पदानाम् अर्थः कः इति सः जानाति इत्यर्थः। अयं शब्दः प्रसिद्धः इत्युक्ते घटरूप अर्थं बोधयितुं
बहवः शब्दाः सन्ति तेषु घटशब्दः प्रसिद्धः इत्यर्थः न। प्रसिद्धशब्दस्य अयं शब्दः कम् अर्थं बोधयति, कस्मिन् अर्थे अयं शब्दः शक्तः इति जानाति इत्यर्थः। तर्हि प्रसिद्धपदसमभिव्याहारात् कमलस्य मध्यगते मधुपानं कुर्वती दृश्यमाने तादृश कश्चन कीटविशेषः कमलस्य मध्यभागे उदरे पिबन् वर्तते इति दृष्ट्वा भ्रमरे मधुकर शब्दस्य संगतिं गृहीत्वा शक्तिं गृहीत्वा अयं शब्दः मधुकर शब्दः मधुकीट परः तस्मिन् शक्तः इति जानाति। संगतिं गृहीत्वा संबन्धग्रहः तस्य भवति इत्यर्थः। संगतिं गृहीत्वा वाक्यार्थं विशिष्टार्थं प्रतिपद्यते प्राप्नोति यथा तथा कारीर्या वृष्टिकामो यजेत इति विधिवाक्ये इत्यत्र विधिवाक्ये लोकप्रसिद्धार्थ वृष्ट्यादिपद समभिव्याहारात् प्रसिद्धार्थ समभिव्याहारात् अलौकिक भावनायां विधेः संगतिं गृहीत्वा विध्यर्थः शाब्दी भावना इति संगतिं गृहीत्वा विधिवाक्यार्थं विशिष्टवाक्यार्थं पुरुषः बुध्यते। तस्मात् अबोधकत्वलक्षणम् अप्रामाण्यं विधेः नास्ति। उक्तेषु उपायेषु अधुना कम् उपायं प्रदर्श्य सिद्धान्ती स्वकीयं पक्षम् उपस्थापितवान् अस्ति इत्युक्ते अन्तिमम् उपायं सान्निध्यतः सिद्धपदस्य इत्युक्तं किल, स एव अन्तिमः उपायः, शक्तिग्रह उपायेषु अन्तिमः उपायः। तम् उपायम् आदायैव अत्र शक्तिग्रह प्रकारः कीदृशः इति सिद्धान्तिना निरूपितः वर्तते। इतः परम् अन्यया रीत्या कश्चन प्रश्नः सिद्धान्ती स्वयं पूर्वपक्षिणः प्रश्नम् अनुद्य उत्तरं यच्छति। कः प्रश्नः? न च संवादाभावात् अप्रामाण्यं समनन्तरभावि प्रतिनियतफले वृष्ट्यादौ संवादस्यापि संभवात्। कः अर्थः? संवादः इति कश्चन शब्दः, तस्य कः अर्थः? सफलप्रवृत्तिः। अर्थात् एकेन आचार्येण एकं वाक्यं प्रयुक्तं, तस्मिन् वृक्षे फलानि सन्ति इति। शिष्यः गत्वा फलानि आनयति। अधुना पश्यन्तु, आचार्यवाक्यं श्रुत्वा शिष्यस्य प्रवृत्तिः उत्पन्ना, सा प्रवृत्तिः अपि सफला वर्तते। इत्युक्ते शिष्यः गत्वा फलानि सम्पादितवान्। एवमेव अन्यत् स्थलं किञ्चित् चिन्तयन्तु, केनचित् उक्तं तत्र फलानि वर्तन्ते वृक्षे इति, परन्तु गत्वा पश्यामश्चेत् फलानि न सन्ति। अधुना अस्य या प्रवृत्तिः उत्पन्ना सा प्रवृत्तिः निष्फला, अर्थात् संवादो नास्ति, सफल प्रवृत्तिर्नास्ति। तद्वत् प्रकृतस्थले पूर्वपक्षी कथयति कारीर्या वृष्टिकामो यजेत इति वाक्येन किञ्चित् कर्म विधीयते, काचन इष्टिः विधीयते। तस्य समनन्तरम् अनुष्ठान समनन्तरं यदि वृष्टिः न जायेत तर्हि अत्र संवादो नास्ति, संवादाभावः एव भवेत् इति पूर्वपक्षी पृच्छेत्। तथा नास्ति, संवादः एव अस्ति। कारीरियुष्टेः अनुष्ठान समनन्तरं वृष्टेः दृश्यमानत्वात् वृष्टिः अवश्यं जायते इति कः कथयति? सिद्धान्ती कथयति। अतः भवता एवं न प्रष्टव्यम्।
न च संवादाभावात् अप्रामाण्यं सफल प्रवृत्ति अजनकत्वात् विधेः अप्रामाण्यम् इति न च प्रष्टव्यम्। कुतः? समानन्तरभावी कारीरिष्टेः अनुष्ठान समानन्तरभावी समानन्तरमेव प्रतिनियत फले अवश्यं भावी फले वृष्ट्यादौ संभवात् अत्र सफल प्रवृत्ति जनकत्वमेव वर्तते, संवादः एव अस्ति इति सिद्धान्ती कथयति। तदुपरि काचन शंका, अनियत दृष्ट फले चित्रायागादौ प्रतिनियत जन्मांतर फले ज्योतिष्टोमादौ च संवादः कथम्? कः अभिप्रायः? भवता कारीरिष्टि विषये किञ्चित् उक्तं संवादत्वं वर्तते इति, परन्तु अन्यत्र सर्वत्र एवमेव अस्ति इति न। पश्यन्तु, चित्रया यजेत पशुकामः इति वाक्यम् अस्ति। अनेन वाक्येन चित्राख्या इष्टिः विधीयते पशुरूपफलोद्देशेन। तस्याः अनुष्ठान समनन्तरं पशुप्राप्तिः सर्वत्र न दृश्यते, नियमेन न दृश्यते। एवमेव ज्योतिष्टोमेन स्वर्गकामो यजेत इति एकं वाक्यम्। अनेन वाक्येन स्वर्गरूपफलोद्देशेन ज्योतिष्टोमाख्ययागः विधीयते। तस्य अनुष्ठान समनन्तरं स्वर्गप्राप्तिः नास्ति, लोके तथा न दृश्यते। जन्मान्तरकृत फलम् अनुभूय पश्चादेव सः स्वर्गं प्राप्नोति। तर्हि एतादृशस्थले संवादः कथं भवता वक्तुं शक्यते इति प्रश्नः। अनियत दृष्टफले चित्रादौ, दृष्टफलम् अत्र पशुः, अनियत दृष्टफले चित्रायागादौ प्रतिनियत जन्मांतर फले अदृष्टफले ज्योतिष्टोमादौ च संवादः कथम् इति चेत् तत्र सिद्धान्तिना अवश्यं फलप्राप्तिः अनुष्ठान समनन्तरं भवति इति वक्तुं न शक्यते सिद्धान्तिनापि। एतादृश क्लेशवारणाय एव अस्मिन् मीमांसा शास्त्रे स्वतः प्रामाण्यवादः अङ्गीकृतः। इत्युक्ते कः अर्थः? पश्यन्तु, ये परतः प्रामाण्यम् अङ्गीकुर्वन्ति तेषां मते एव संवादादीनाम् अपेक्षा वर्तते। स्वतः प्रामाण्यवादिनां तु एतादृशः संवादापेक्षारूपक्लेशः नास्ति। ज्ञानं यदा उत्पद्यते तदानीं प्रामाण्यसहितमेव उत्पद्यते। तत्र विद्यमानम् अप्रामाण्यं तु दोषज्ञानेन बाधज्ञानेन वा अनन्तरं ज्ञायते। अर्थात् शङ्खः पीतः इति ज्ञानम् उत्पन्नं चेत् उत्पत्तिवेलायां तत्र प्रामाण्यं वर्तते एव। अनन्तरं मम इन्द्रियं सम्यक् नास्ति इति दोषज्ञानं यदा उत्पन्नं तदानीं पूर्वं यज्ञानम् उत्पन्नं शङ्खः पीतः इति ज्ञानं तत् अयथार्थः इति ज्ञानगतम् अप्रामाण्यं गृह्यते दोषज्ञानेन। एवमेव कश्चन आगत्य वदति तत्र फलानि वर्तन्ते इति मिथ्या वदति। तद्वाक्यं श्रुत्वा मम ज्ञानम् उत्पन्नम्, उत्पत्तिवेलायां तत्र प्रामाण्यमेव गृह्यते, अप्रामाण्यं न गृह्यते। परन्तु तदनन्तरं यदा ज्ञायते तत्र फलानि न वर्तन्ते, अनेन मिथ्या उक्तमिति, तदानीं बाधज्ञानात् पूर्वोत्पन्ने ज्ञाने अप्रामाण्यं गृह्यते। तथा च उत्पत्तिवेलायाम् एव ज्ञाने प्रामाण्यं गृह्यते एव। अप्रामाण्यमेव दोषज्ञानात् बाधज्ञानाद्वा ज्ञायते। तथा च विधिवाक्यश्रवणोत्तरं यज्ञानम् उत्पद्यते तज्ज्ञानं प्रामाण्यसहितमेव उत्पद्यते।
तत्र प्रामाण्य ज्ञानार्थं ज्ञानगत प्रामाण्यम् अवगन्तुं संवादादीनाम् अपेक्षा एव नास्ति अस्मिन् शास्त्रे। अतएव पूर्वम् अन्यदर्शनरीत्या उत्तरं दातुं यत्नः सिद्धान्तिना कृतः। अधुना तु स्वमतरीत्या उत्तरं दीयते। कथम्? एवं तर्हि स्वतः प्रामाण्य अभ्युपगमात् अस्माकं मीमांसकानां नास्ति क्वापि संवादाद्यपेक्षा। तस्मात् अबोधकत्व सापेक्षत्वयोः अबोधकत्व रूपम् अप्रामाण्यं नास्ति इति पूर्वं प्रतिपादितम्। अधुना तु सापेक्षकत्व संवादादि सापेक्षकत्व रूप अप्रामाण्यमपि नास्ति इति प्रतिपादितम्। तदेव वदति तस्मात् अबोधकत्व सापेक्षत्वयोः अप्रामाण्यकारणयोः अभावात् विधेः स्वतः सिद्धं प्रामाण्यम् अपन्नोतुं दूरीकर्तुं न शक्यं। तस्मात् विधेः अबोधकत्व रूपम् अप्रामाण्यमपि नास्ति, अन्य सापेक्षत्व रूपम् अप्रामाण्यमपि नास्ति इति अस्मिन् अधिकरणे विषयः निरूपितः। अत्र उक्तस्य समग्रस्यापि विषयस्य संग्रहः श्लोकद्वयेन कृतः वर्तते। अबोधको बोधको वा विधिः धर्मे प्रमाणं न वा धर्मबोधकः न वा इति संशयः। पूर्वपक्षः उच्यते न तावद् बोधको विधिः विधिना धर्मः न बोध्यते। कुतः? शक्तेः अलौकिके धर्मे अलौकिक पदार्थे शक्तिग्रहः न संभवति, धर्मस्तु अलौकिकः इति भवतैव उक्तं। तस्मात् शक्तेः अलौकिके धर्मे ग्रहणं दुर्घटं यस्मात् कारणात् अलौकिके धर्मे शक्तेः ग्रहणं दुर्घटः इति समन्वयः कर्तव्यः। तदानीं सिद्धान्तिना उत्तरं दीयते समभिव्याहृते धर्मे शक्तिग्रहण संभवात् शक्तिग्रहः संभवति। कुतः? समभिव्याहृते प्रसिद्धपद समभिव्याहारात् तत् समभिव्याहृते धर्मे तत्सन्निधौ पठितः धर्मः तस्मिन् विषये समभिव्याहृते धर्मे शक्तिग्रहण संभवात्। किंच बोधकस्य विधेः आत्वं प्रमाणत्वम् इत्युक्ते प्रामाण्यग्रहणे अन्य अपेक्षा नास्ति इति उच्यते। बोधकस्य विधेः मात्वम् अनपेक्षतया अन्य अपेक्षतया नास्ति, स्वतः सिद्धम् इति कृत्वा धर्मे विधिः प्रमाणं भवति इति अस्मिन् अधिकरणे निरूप्यते। अत्र समापयामः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युक्तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।